श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देव त्वं शरण्यो कहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देव त्वं शरण्यो कहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देव त्वं शरण्यो कहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोकपञ्चकमेतद्यो
लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्ति चाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं।
भावासक्तीच्याखिलानंदमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोक पंचकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिचाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोक पंचकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिचाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोक पंचकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते
घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिचाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिचाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपाद श्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं न प्रभो विश्वमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशात् सजूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। नान्यस्त्रातां नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुत्थरास्मान् नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गप्राप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिचाखिलानन्दमूर्ते घोरात् कष्टादुत्थरास्मान् नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठे नियतो भक्त्या स श्रीदत्तप्रियो भवेत्।